ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं
तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः।
संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः।
जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः।
जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः।
सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं
सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि
प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं
संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ
संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः। ॐ ह्रां
संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः।
संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः।
जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः।
संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुं संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः।
सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् सः
सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि
प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः जपाकुसुम
संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः।
जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रूं सः सूर्याय